ॐ ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतम् भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि सद्गुरुं तं नमामि। वन्दे संस्कृतमातरम्। सादरं नमस्काराः। उत्तरप्रदेश संस्कृतसंस्थानं निरन्तरं समग्रेऽपि उत्तरप्रदेशे संस्कृतस्य प्रचाराय प्रसाराय च सन्नद्धम्। अनेन सञ्चालितायाः सद्यस्क संस्कृतभाषाशिक्षणयोजनायाः नवम्बर् मासीय सरलसंस्कृतभाषाशिक्षण प्रशिक्षुकाणां परतया प्रेरणासत्रमिदं मान्यनिदेशकस्य विनय श्रीवास्तवस्य अनुमत्या समायोज्यते। तत्र भवतीनां च सुहृदयानां हृद्यं स्वागतम् अभिनन्दनम्। सत्रस्य अस्य प्रेरणादातृरूपेण प्रशासनकः डॉक्टर दिनेश मिश्र महाभागाः, निदेशकः योजना प्रमुखः भगवान सिंह चौहानः, संयोजनं ये अकुर्वन् ते सर्वेपि पदाधिकारिणः, योजना समन्वयकं धीरज मैठाणी समेत्य, प्रशिक्षण समन्वयिको दिव्यरञ्जनौ, सहयोगिनी च समन्वयिका राधा शर्मा च अत्र विद्यन्ते एव। सर्वेषामपि भवतां स्वागतम् अभिनन्दनम्। परमं सौभाग्यम् अस्माकं यत् अद्यतनसत्रस्य अस्य वक्तृरूपेण अत्र विराजते संस्कृतसमाराधने नित्यं निरन्तरं लग्नः संस्कृतविद्वान् स्वामी जनार्दनाचार्यः महाभागः। श्रीमतः उपस्थित्य सत्रमिदं सुशोभते। अद्यतने सत्रे भवतीनां स्वागतं। महोदयस्य एव मार्गदर्शनम् अस्मिन् सत्रे वयं प्राप्स्यामः। अस्तु, तावत् सर्वप्रथमं वयं मङ्गलाचरणे मातरं सरस्वतीं वन्दनां कर्तुं, सरस्वती मातु समाराधयितुं प्रशिक्षार्थिनीं मन्त्रिताम् आह्वयामि। मन्त्रिता भगिनी। सर्वेभ्यो नमो नमः। अहं भवतां सर्वेषां समक्षे सरस्वतीवन्दनां प्रस्तुत करोमि। मातृप्रणाम 1 2 3। या वन्देन्दु तुषारहा धवला, या शुभ्रवस्त्राम्बृता, या वीणावरदण्डमण्डितकरा, या श्रीपद्मासना, या ब्रह्माच्युतशा। सरस्वती भगवती निःशेषजा व्यापहां शुक्लां ब्रह्मवि सारपरमा मद्यां जगद्व्यापिनी वीणा पुस्तकधारिणी मभयदाम्, जाड्यान्धकारापहाम्
हस्ते स्फाटिकमालिकां विदधति पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीम् बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदाम् बुद्धिप्रदां शारदाम् माता प्रणाम 1 2 3 स्वस्ति नमो नमः अस्तु शारदा वन्दनां कर्तुं सादरं धन्यवादः मन्त्रितायै। अधुना संस्थानस्य गौरवगाथां संस्थानगीतिकां गातुं प्रशिक्षार्थिनीं सोनमम् अहं सस्नेहं निवेदयामि। सोनम। नमो नमः सर्वेभ्यः। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिफलमलं निजसंस्कृतिं जनमोहिनीं सम्भाषयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् उत्तरप्रदेशजमाद्भुतं वसुधादिकविकमनीयरचनासारकं गुणिमन्दिरम् भवभूति पंचमवेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शयत् कवि संस्कृतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् प्राकृतकवित्वविकाशकं मृदुपालिकाव्यविभावकं पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकं भाषाप्रसारणधर्मलीनम् अलौकिकं बुधभावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् योगप्रयोगपुरोहितादिषुराष्ट्रवैभवरक्षकम् निद्रानिमीलितचक्षुषामृतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीनकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् उत्तरप्रदेशजमाद्भुतम्। धन्यवादः। धन्यवादः भगिन्यै। अधुना समागतानां स्वागतं कर्तुं समग्रयोजना यस्य नेतृत्वे निर्बाधगत्या प्रचलति तं सद्यस्कसंस्कृतभाषाशिक्षणयोजनायाः समन्वयकं धीरज मैठाणी महोदयम् आकारयामि। महोदय। वन्दे संस्कृतमातरं। ध्वनिः श्रूयते? श्रूयते। ॐ महाव्याकरणाम्भोधिमन्थमानसमन्दरं कवयन्तं रामकीर्त्या तु हनुमन्तमुपास्महे। ॐ पावकानः सरस्वती वाजे बिल्वाजिनीवती यद्यं वस्तुधिया वसु।
आभासिकमाध्यमेन सञ्चाल्यमानस्यास्य प्रेरणसत्रेऽस्मिन् माता सहभाग्येन अस्मन्मध्ये समागताः श्रीमन्तः अस्माकं सुपरिचिताः हरि ओम् जी महोदय। ये आयाति वा? आयाति। तो अद्य उत्तरप्रदेश संस्कृत संस्थानेन सञ्चालिताया प्रथम द्वितीय स्तरीय संस्कृत भाषा शिक्षण कक्षाणां समेकितरूपेण समायोजितस्य प्रेरणासत्रस्य अस्य मुख्यवक्तृत्वेन समागताः स्वामी श्री जनार्दनाचार्य महोदयाः अस्माकम् अत्यन्तं सौभाग्यमस्ति यत् अद्य वयं भवदीयं मार्गदर्शनम् अवाप्य कथम् एतासां कक्षाणां यः स्तरः अस्ति तस्य वर्धनं भवेत् तद्विषये वयं सर्वेपि भवतां मार्गदर्शनं प्राप्स्यामः। स्वामिवर्याः वेदान्तदर्शन इत्यादिषु प्राच्य विद्यायां मूर्धन्यविद्वांसः विद्यन्ते। अस्माकं मम तु नाम स्वीकरणे अपि सङ्कोचः अस्ति। गुरुवर्याणां मुख्यशिष्यत्वेन भवन्तः विद्यन्ते। अधुना श्रीनिवास सेवार्थन्यास अथ च श्रीनिवास संस्कृत विद्यापीठ माध्यमेन श्रीमन्तः संस्कृतस्य संस्कृतेश्च संरक्षणाय समर्पिताः सन्ति। देहल्यां, चण्डीगढे, जयपुरे इत्यादिषु 10 स्थलेषु शैक्षणिकसंस्थाः महोदयानां निर्देशने सञ्चाल्यन्ते। तत्र प्रायेण 400 छात्राणाम् आवासः, भोजनम्, उपचार इत्यादि व्यवस्था निःशुल्करूपेण तत्र सञ्चाल्यते। भवन्तः अनेक आश्रमाणां गुरुकुलानां च सञ्चालनं तान् अतिरिच्य सामाजिक कार्याणि अन्यानि च संस्कृते सम्बद्धेषु बहुषु उपक्रमेषु भवतां तत्र अहर्निशं व्यापृतिर्भवति। अथ च ग्रन्थनिर्माणं, कला एवं संगीत प्रवचन व्याख्यानम् इत्यादीनां अपि भवतां तत्र सहभागिता वरिवर्तते। छात्रोपयोगिनां ग्रन्थानां लेखने, सम्पादने, अनुवादे च भवतां विशिष्ट भूमिका तावत् वर्तते। तस्मिन् क्रमे 7 ग्रन्थाः भवद्भिः तावत् सम्पादिताः। कामधेनु वंशस्य गोमातॄणां रक्षण हेतवे श्रीनिवास गोशाला अपि तत्र देहल्यां सञ्चाल्यते, यत्र 35तः अधिकसंख्यकानां गोवंशानां भरणपोषणं तत्र क्रियते। अथ च एकं निःशुल्क धर्मार्थ आयुर्वेदिक औषधालयः अपि तत्र सञ्चलति, यस्मिन् प्रतिदिनं शताधिकरोगिणः लाभं स्वीकुर्वन्ति। भवतामेव निर्देशने श्री वेङ्कटेश भगवतः मन्दिरमपि सञ्चाल्यते। अथ च पत्रकारिता क्षेत्रे अपि भवदीयम् उल्लेखनीयं कार्यं तत्र सर्वैरपि सुज्ञातमस्ति। लक्ष्यचिन्तनं, योगालोकः, वंशी, संस्कृतसंवादः, संस्कृतवाणी इत्यादिषु पत्रिकासु प्रकाशनं सम्पादनकार्यं तत्र 11+2सहस्रतमात् अब्धात् निरन्तरं तत्र सञ्चलन्ति। वर्तमनि भवन्तः
श्रीनिवास शैवार्थ न्यासः श्रीनिवास संस्कृत विद्यापीठम् इत्यनयोः तत्र अध्यक्षत्वेन सञ्चालनं कुर्वन्ति। अथ च भवदीय निर्देशने श्रीनिवास वेंकटेश मन्दिरं, श्रीनिवास आश्रमः, श्रीनिवास गोशाला, धर्मार्थ आयुर्वेदिक औषधालयः, श्रीनिवास हृदयरोग चिकित्सा केन्द्रम् इत्येषां सञ्चालनं भवद्भिः तत्र निरन्तरं क्रियते। तो एवं यदि महोदयस्य वृत्तं वयं पश्यामश्चेत् अस्माकं कृते अपि एकेन जनेन कथम् एतावन्ति कार्याणि सञ्चाल्यन्ते तत्रापि अत्यन्तं व्यवस्थितरूपेण। मदीयमपि सौभाग्यमस्ति यत् 12+2 वर्षे श्रीनिवास संस्कृत विद्यापीठे अपि मया अध्ययनं कर्तुम् अवसरः लब्धः। तत्र गुरुवर्याणां निर्देशने सिद्धान्तकौमुदी योजना सञ्चालिता। तत्र अहमपि तत्र छात्ररूपेण समागतः आसम्। मदीयं यत् जीवनमस्ति मुख्यतया संस्कृतक्षेत्रेण सम्बद्धं तज्जीवनं श्रीनिवास संस्कृत विद्यापीठादेव समारब्धम् इति वक्तुं तावत् संकोचं न करोमि। तो सिद्धान्त योजना, लघु सिद्धान्त कौमुदी योजना एवं अष्टाध्यायी अमरकोश इत्येषामपि ग्रन्थाणां भवदीय मार्गदर्शने अहमपि एकं तु गुरुकुलेषु यत् शिक्षणं भवति तत् केनचित् परिषदा विश्वविद्यालयेन भवति औपचारिकं, परन्तु भवतः औपचारिक शिक्षणेन सह महान् लाभं प्राप्नुवन्ति। तो अद्य भवन्तः मध्ये समागतः, भवतां वयं सर्वे अपि सस्नेहम् अभिनन्दनं स्वागतं च कुर्मः। नूनमेव भवादृशाः विद्वांसः यदा अस्माकं निवेदनं श्रुत्वा तत्र निवेदनं स्वीकृत्य च अस्मान् आगत्य सनाथि कुर्वन्ति, तदा अस्मादृशाणां ये तत्र लघु संस्कृतसेवकाः सन्ति तेषामपि उत्साहः वर्तते अग्रे इतोपि कार्यं कर्तुं तत्र प्रेरणा अवाप्यते। उत्तरप्रदेश संस्कृत संस्थानं निरन्तरं 2020 तमात् वर्षात् कोरोनोत्तरम् आभासिक माध्यमेन संस्कृत भाषा शिक्षण कक्षाणां सञ्चालनं कुर्वन् वर्तते। अनेन सहैव गृहे गृहे संस्कृत योजना, या योजना उत्तर प्रदेशस्य प्राथमिक विद्यालयेषु सामुदायिक केन्द्रेषु सञ्चलति। अथ च त्रैमासिक योजना अंतर्गतं योग पौरोहित्य ज्योतिष इत्येषां त्रैमासिकं प्रशिक्षणम् अपि निरन्तरं निर्बाधगत्या प्रचलदस्ति। कोरोना अनन्तरं सर्वेपि विश्वविद्यालयाः, सर्वेपि शैक्षिकसंस्थाः, सर्वाः अपि शैक्षिकसंस्थाः आभासिक माध्यमेन शिक्षणं विधातुं बहु धनं तत्र व्ययीकृतवन्तः, परन्तु तैः तावत् साफल्यं न अवाप्य। इदानीं ध्वनिः श्रूयते। काचित् बाधा आगता। तो अनन्तरं 4,000 इदानीं 3,000 अधुना यदस्ति प्रति मासस्य प्रतिशतं, तो तत् 2,000 पञ्जीयनं प्रतिमासमत्र भवति। तदाधारेण प्रायेण 50 कक्षाः प्रतिमासं प्रचलन्ति 50 शिक्षकाणां माध्यमेन। एतेषां कक्षाणां सञ्चालनं 20 दिवसात्मकम् अस्ति। तस्मिन्नेव वयं 10 दिनानाम् अनन्तरं यदा शिक्षा तत्र ज्ञातुं प्रयतन्ते, केचित् वा तत्र वक्तुं तत्र प्रथिता भवन्ति, तदा अस्माभिः एतादृशम् एकं प्रेरणासत्रं समाचर्यते, यत्र भवादृशाणां वक्तॄणां
पाथेयं स्वीकृत्य कथम् एताः कक्षा इतोपि सुव्यवस्थिताः स्युः तदर्थं वयं मार्गदर्शनकामनया सत्राणि एतानि सञ्चालयेम। अधुना पूर्वं यथा स्थितिः आसीत् तदपेक्षया अधुना किञ्चित् संस्कृतस्य कृते इतोपि सौविध्यम् आनुकूल्यं च तत्र दृश्यते यस्मिन् सर्वकारप्रतया भवतु वा पुनः व्यक्तिगतसंस्थानां प्रतया भवतु वा अन्ये समाजस्य अभिमुखीकरणं तावद् निरन्तरं विविधैः उपक्रमैः विधीयमानं विद्यते येन संस्कृतक्षेत्रे संभावनानाम् अधिकता निरन्तरं लक्षिता भवति। तो एकम् इतोपि अस्ति यत् संस्कृतसंवादः यः श्रीनिवास विद्यापीठात् प्रकाश्यते स्म तत्र वेद प्रकाश महोदया ये सन्ति तो 2019 तमात् वर्षात् अहमपि तस्य सम्पादक मण्डले अस्मि। तो इत्यपि एकं सौभाग्यमस्ति यत् यस्मात् गुरुकुलात् अस्माभिः अधीतं तस्यैव एकं कार्यं यत् निरन्तरं चलति स्म तत्रैव एकं सहभागितां निर्वोढुं मयापि अवसरः लब्धः। तो अधुना विविधानि यानि यद्यत् कार्यं इदानीं संस्कृतक्षेत्रे सर्वकारपरतया क्रियते तो तस्मिन्नेव भारत सर्वकारः संस्कृतस्य आयुर्वेदिक विद्यायाश्च उन्नयनाय आयुर्वेद गुरुकुलम् इत्यस्य स्थापनाय एकम् ऐतिहासिकं निर्णयं स्वीकृतवती। तो यस्य अन्तर्गतं सार्धसप्तवर्षाणां बैचलर ऑफ आयुर्वेदिक मेडिसिन एवं सर्जरी कार्यक्रमः सञ्चालयिष्यते यस्मिन् भौतिक विज्ञानं रसायनिक विज्ञानम् इत्येते विषये सार्धमेव संस्कृतस्य अध्ययनं भविष्यति येन आयुर्वेदस्य मूलस्रोतः संस्कृतं माध्यमेनैव तत्र पाठनम् अध्यापनं च कारयिष्यते। तो समग्रे देशे अस्य नूतनपाठक्रमस्य आरम्भेण संस्कृताध्येतृ छात्राणां कृते जीवनवृत्तिं सुनिश्चेतुं तावत् एका नूतन अवसरः समुपलब्धः जातः वर्तते। तो अस्माकं ये छात्राः सन्ति ते अपि नाम एता अत्र केवलं गुरुकुलीय छात्राः न सन्ति गुरुकुल छात्राणाम् अपेक्षया आधुनिक छात्राः आधुनिक माध्यमेन ये अध्ययनं कृतवन्तः गृहिण्यः अभियन्तारः प्रशासनिक अधिकारिणः कोरोना यदा द्वितीया लहरी आगता तदा एव आसीत् यत् इदानीं कोरोना समाप्तः तदा ऑफलाइन कार्यं करणीयम् ऑनलाइन किञ्चित् न्यूनं शनैः शनैः न्यूनं करणीयं। द्वितीया लहरी यदा आगता तदा अत्र अस्माकं कक्षाणां माध्यमेन IS स्तरीयाः जनाः 10 जनाः सर्वकारं निवेदितवन्तः एषा कक्षा निरन्तरं प्रचलेत् तदर्थं पुनः संस्थानेन इयं योजना निरन्तरं तावत् कृता। तो अधुना यद्यत् कार्यं 2020 तमात् वर्षात् जातमस्ति तद् अस्माकं प्रशिक्षण प्रमुखाणां सुदिष्ट महोदयानां नेतृत्वे मार्गदर्शनेन निर्विघ्नतया सम्पन्नं पुनः मध्ये मध्ये भवादृशाणां प्रवक्तॄणाम् अपि वयं मार्गदर्शनम् आशीर्वादं च प्राप्नुमः तस्य प्रभारेण एतत् सर्वमपि जायमानमस्ति। तो भवतां पुनः एकवारं हृदयं स्वागतम् अभिनन्दनं च व्याहृत्य अहं तावत् आत्मानं धन्यं मन्ये। अद्य ये अस्माकं कार्यालये परते अधिकारिणः सन्ति तेषामपि हृदयेन स्वागतं करोमि। अस्माकं ये समायोजकाः प्रशिक्षकाः सन्ति निरन्तरम् अत्यन्त माता अनुरागेण कक्षाणां सञ्चालनं कुर्वन्ति अत्यन्तम् आत्मीयभावेन संस्कृतसम्भाषणं कुर्वन्ति तेषामपि स्वागतं। ये छात्राः अस्मिन् कार्यक्रमे सहभागितां निर्वक्ष्यन्ति तेषामपि स्वागतम्। अन्ये ये योजनया सम्बद्धाः सन्ति प्रत्यक्ष परोक्षरूपेण येषां सहयोगः अस्माभिः अवाप्यते
तेषां सर्वेषामपि आदं स्वागतम् अभिनन्दनं च व्याहृत्य अहं तावत् विरमामि। जयतु संस्कृतं, जयतु भारतम्। अग्रे सारणी अस्ति। स्वागतकर्त्रे योजना समन्वयकाय भवते सादरं धन्यवादाः। सम्प्रति अनुभवकथनाय साम्प्रतं वयं प्रशिक्षार्थिनीं हिमानीम् अधुना आकारयामि। सर्वेभ्यः नमो नमः। क्षम्यताम्। चलम्। मम नाम हिमानी चौधरी। अहं मेरठ जनपदे निवसामि। अहं स्वतः विविधानि वेदज्ञानं प्राप्तुम् इच्छामि। सर्वे वेदाः तु संस्कृतभाषायाम् एव सन्ति। अहम् अनुदितान् वेदान् अपि आनीतवती, परञ्च लाभः न अभवत्। अतः यदा सत्यं ज्ञानम् इष्टं तदा स्वतः मूलभाषायाम् एव ज्ञानस्य प्राप्तिः करोतु। तदा अहं संस्कृतं देववाणीं पठितुम् इच्छामि स्म। मम सखी माम् उत्तरप्रदेश संस्कृत संस्थान विषये सूचनां दत्तवती। झटिति अहं पञ्जीकरणम् अपि कृतवती। अधुना अहं प्रतिदिनं कक्षायाम् आगच्छामि। अध्ययनसमये समस्याः अपि आगच्छति एव, परञ्च मम परिचिताः मित्राणि च सहायतां कुर्वन्ति। अहं हृदयेन मम शिक्षकस्य कृते धन्यवादं करोमि। अहम् अस्माकं मुख्यमन्त्रिभ्यः श्री आदित्यनाथ योगिवर्येभ्यः उत्तरप्रदेश संस्थानस्य च अपि भूरिशः हृदयेन धन्यवादं विज्ञापयामि। एकं वारं पुनः सर्वेभ्यो नमो नमः। जयतु संस्कृतं, जयतु भारतं। पठतु संस्कृतं, वदतु संस्कृतं, प्रचारयतु संस्कृतं। धन्यवादः। अस्तु, अनुभवकथनाय धन्यवादाः भगिन्यै। अधुना संवादार्थम् अहम् आकारयामि कुमुद सिंह भगिनीं। लीला नमो नमः। नमो नमः सखी, कथमस्ति? हाँ, अहं कुशलिनीम् अस्ति सखी। इदानीं किं करोति? किम् अहं वार्तालापं कर्तुं शक्नोमि? हाँ, अहं संस्कृतकक्षां करोस्मि स्म। इदानीम् अहं वार्तालापं कर्तुं शक्नोमि। भवती संस्कृतभाषां किमर्थं पठति? ओ सखी, मह्यं संस्कृतभाषा बहु रोचते, अतः अहं संस्कृतभाषां पठामि। ओह, संस्कृतकक्षां करोति। एषा कक्षा कुत्र भवति? संस्कृत कक्षा उत्तर प्रदेश संस्कृत संस्थान द्वारा भारत देशे काश्मीरतः कन्याकुमारी पर्यन्तं सर्वत्र कक्षां भवन्ति। सखी, संस्कृत कक्षा कति वादनपर्यन्तं भवति? सखी, प्रातः काले 8:00 रात्रिकाले 8:00 कक्षां भवन्ति। छात्राः स्वयं समयानुसार कक्षां कुर्वन्ति। कियत् काले भवती संस्कृतं वक्तुं समर्था अभवत्? ओ सखी, अहं बहुवारं कक्षां करोमि, किन्तु सम्यक्तया न वदामि। अहं प्रयासरता अस्मि। भवती अन्य स्थाने अपि कक्षां करोति किम्? न महोदय, न सखी, अहम् अन्य कुत्रापि स्थाने कक्षां न करोमि। संस्कृत भाषायाः पठन सामग्री कुतः मिलति? न सखी, संस्कृत भाषा बहु निःशुल्क अस्ति। इदं शिक्षण व्यवस्था भिन्ना भवति। दूरवाण्या ऑनलाइन कक्षां भवन्ति। PDF द्वारा संस्कृत माध्यमेन शिक्षां पाठयन्ति। सामग्री क्रीणाति जरूरत नास्ति, आवश्यकता नास्ति। भवत्याः संस्कृत कक्षायाः अनुभवः कथमस्ति?
सखी संस्कृत कक्षा भाषा बहुत सरला मधुराच अस्ति। एषा भाषा एका चिकित्सा अपि अस्ति। संस्कृत शब्दान् उच्चारणेन अस्माकं वर्ण उच्चारस्थानानि स्पष्टाः भवन्ति, वाचा अपि स्पष्टा भवति, प्राणवायुकोशे उत्तम कार्य कुरुतः, आत्मविश्वासः अपि वर्धते। कक्षायाः प्रशिक्षकाः उत्तमाः सन्ति। संस्कृत माध्यमेन सम्भाषणं सहजतया सरलतया आनन्देन पठामः। संस्कृत गीतं गायन्ति, कथां च शृण्वन्ति, अतः भाषा प्रति अस्माकं रुचि वृद्धा गतम्। ध्वनिः न आगतं महोदय। कृपया सखी संस्कृत भाषा पठनाय अधिकां सूचनां ददातु सखी। उत्तर प्रदेश संस्कृत संस्थान द्वारा, सरकार द्वारा, भाषा विभाग द्वारा च इयं योजना प्रचाल्यन्ते। यदि भवती अपि संस्कृत भाषां पठितुम् इच्छते तर्हि sanskritsambasan.com इत्यत्र शीघ्रं पञ्जीयनं कारयतु। आयुसीमा अपि अस्ति किम्? आयुसीमा नास्ति। बालकः, वृद्धः, स्त्रीपुरुषः सर्वे कक्षा कर्तुं शक्नुवन्ति। यत्र उच्चनीच भावना अपि नास्ति। अस्तु अस्तु सखी, अहं शीघ्रमेव पञ्जीयं कारयामि। निश्चयेन अहं संस्कृत सम्भाषण कक्षाम् अपि कारयामि। स्वबालकान् अपि प्रेरयिष्यामि। अस्तु सखी, धन्यवादः सखी। नमो नमः, पुनः मिलामः। अस्तु सखी, स्वागतम् अस्ति, पुनः मिलामः सखी। धन्यवादः, नमो नमः। धन्यवादः सखी, नमो नमः। भगिनीभ्यां धन्यवादाः, बहुशः धन्यवादाः। अधुना अस्माकं पुरतः सः कालः समायातः, यस्य प्रतीक्षायां वयम् अधुना पर्यन्तं स्मः। अद्यतनं व्याख्यानं प्रस्तोतुं श्रीनिवास सेवार्थन्यासस्य अध्यक्षं संस्कृत शास्त्रानुशीलने निरन्तरं निमग्नं स्वामिनं जनार्दनाचार्यं सादरं समाकारयामि, यत् अस्मान् उद्बोधयन्तु इति। श्रीमन्। ॐ ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। उत्तर प्रदेश संस्कृत संस्थानेन आयोजिते अस्मिन् संस्कृत भाषा शिक्षण कार्यक्रमे अन्तर्जालमाध्यमेन अत्र सम्बद्धाः संस्कृतज्ञाः, संस्कृतसेवकाः, प्रशिक्षकाः, प्रशिक्षणार्थिनः, छात्राः, कार्यक्रम आयोजकाश्च सर्वेभ्यः मम यथायोग्यम् अभिनन्दनम्। मम ध्वनिः श्रूयते वा? एवम्। इदानीन्तने समये संस्कृतस्य संरक्षणाय, संवर्धनाय, प्रचाराय, प्रसाराय च बहव्यः संस्थाः कार्यं कुर्वन्ति विद्यन्ते। सम्प्रति संस्कृतभाषा संवर्धनार्थं न केवलं भारतदेशे अपि तु विदेशेषु अपि बहुत्र कार्यं प्रचलत् वर्तते। तासु संस्थासु एतत् संस्थानम् अन्यतमं वर्तते उत्तर प्रदेश संस्कृत संस्थानम्। अद्य मम सुपरिचितेन
धीरज मैठाणी वर्येण संस्कृत प्रदेश उत्तर प्रदेश संस्कृत संस्थानेन सञ्चाल्यमानाः ये कार्यक्रमाः तेषां विषये अत्र के कार्यक्रमाः आयोज्यन्ते, के प्रकल्पाः सञ्चाल्यन्ते इति विषये तत्र परिचयः कारितः। तत्र महान् सन्तोषः सञ्जातः। अनेन संस्थानेन संस्कृतस्य संरक्षणाय संवर्धनाय च यत् कार्यं क्रियते तत्र अथवा संस्कृतक्षेत्रे संस्कृतभाषा संरक्षणे संवर्धने च अस्य महती भूमिका वर्तते। अत्र भवन्तः ये अत्र प्रशिक्षणार्थिनः सन्ति सर्वेपि सौभाग्यशालिनः सन्ति, सर्वेपि गौरवभूताश्च सन्ति। किमर्थं? यतोहि वयं संस्कृतं पठामः, संस्कृतभाषायां वार्तालापं कुर्मः। अत्र हेतवः वर्तन्ते अस्माकम् इतिहासपुरुषाः ऋषयः महर्षयः, अस्माकं वेदाः, शास्त्राणि, साहित्यम् एवं च संस्कृतव्याकरणं, पाणिनिव्याकरणम् इति मुख्यं दर्शनम्, अस्माकं शिक्षाप्रणाली, संस्कृति, अस्माकं संस्कृति, भारतीया संस्कृति इत्यादयः नैके विषयाः सन्ति। एतत् सर्वं संस्कृते एव उपनिबद्धं वर्तते। बान्धवाः, सर्वासु भाषासु संस्कृतं प्राचीनतमं वर्तते इति सर्वे जानन्ति। सर्वत्र उच्यते, सर्वत्र भाषणेषु उच्यते, सर्वेषां भाषाणां जननी अपि संस्कृतं वर्तते। संस्कृतस्य व्याकरणादेव अन्यासां भाषाणां व्याकरणस्य विकासम् आपन्नम् इत्यपि श्रूयते सर्वत्र। इत्यपि श्रूयते सङ्गणकस्य उपयोगितायै संस्कृतम् उपयुक्ततमं वर्तते। याः भाषा विद्यन्ते तासु संस्कृतम् उपयुक्ततमम् इति सङ्गणकाय इति उच्यते। एतादृशानि बहुविधानि वाक्यानि बहुत्र संस्कृतकार्यक्रमेषु श्रूयते। सर्वे जनाः अस्य महत्त्वम्, अस्य उपयोगिताम्, अस्याः भाषायाः आवश्यकताम्, अस्याः भाषायाः वैशिष्ट्यं च मौखिकवाचिकरूपेण सर्वे भाषन्ते। प्रायः संस्कृतज्ञानां मुखात् अस्माभिः सदा सर्वदा श्रूयते इदं वचनं यत् पठतु संस्कृतम् इति। किं वा वयं जानीमः यत् किमर्थं संस्कृतपठनार्थं भूयो भूयः तैः वयं निवेदयामहे? तेषां कः अभिप्रायः वर्तते अत्र तेषाम् एतत् कथनस्य? तत्र विचारं कृत्वा अयं निष्कर्षः प्राप्यते, अस्माकं यत् संस्कृतं वर्तते सत् संस्कृतेः आधारः वर्तते। अस्माकं संस्कृतं संस्कृतेः आधारः वर्तते, तदर्थं च संस्कृतम् अध्येयम्। सम्पूर्णेऽस्मिन् जगति याः संस्कृतयः, याः सभ्यताश्च वर्तन्ते तासां मूले तेषां भाषा भवति। तथैव भारतीय संस्कृतेः मूले अपि संस्कृतभाषा वर्तते। भवद्भिः बहुवारं श्रुतं स्यात्, बहुत्र विद्वांसां वक्तव्ये श्रूयते यतः भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। अस्य अर्थः भवति भारतं संस्कृति संस्कृताधिष्ठितम् एव वर्तते। यदि एते यदि संस्कृतं लुप्यते अथवा संस्कृतिः लुप्यते तर्हि भारतत्वं विहन्यात्। वयम् इतिहासम् अवलोकयामः, कापि भाषा, जातिः, संस्कृति यदि सभ्यता नष्टा भवति चेत् तत्र तद् भाषा पूर्वं नष्टा भवति। प्रप्रथमं भाषा नष्टा कृता भवति।
सर्वे जानन्ति एव अस्माकम् इतिहासं जानन्ति एव। सहस्रपूर्वं भारतवर्षे संस्कृतम् एव लोकव्यवहारभाषा आसीत्। संस्कृतभाषायां सर्वेषां व्यवहारः भवति। गृहस्थानां, व्यापारीजनानां, कर्मचारीजनानां, कृषकाणां, सर्वेषां ये केऽपि भवन्ति जनाः, सर्वेषां लोकव्यवहारभाषा भवति संस्कृतं भवति स्म। तेषां मातृभाषा भवति स्म संस्कृतं। परञ्च अरब यूरोप देशीय वैदेशिक आतङ्किभिः भारतस्य भाषोपरि आक्रमणं कृत्वा तत्र भारते अरबी रोमन लिपिम् आरोपितं तैः। अतः इदानीम् अस्माभिः या भाषा मातृरूपेण इदानीं सर्वे उच्यते हिंदी भाषा, तत्र सर्वत्र अरबी, रोमन, पुर्तगाल इत्यादि बहूनां भाषाणां तत्र प्रभावः दृश्यते। अतः भारताधारभूतां भारतीय संस्कृतिं संरक्षितुम् एव अस्माभिः संस्कृताध्ययनम् अवलम्बनीयम्। अत्र प्रश्नः उदेति अत्र कि कथं संस्कृते अस्माकं संस्कृतिः निक्षिप्ता वर्तते इति प्रश्नः उदेति। तत्र वयम् इत्थं रीत्या ज्ञातुं शक्नुमः यत् का नाम संस्कृतिः इति विषये। संस्कृतिः नाम सा या चेतसः आत्मनः वा संस्करणं परिष्करणं च कुर्यात्। इयमेव संस्कृतिः मानवादिगतान् संस्कारान्, चेष्टा, जीवन व्यवस्थाश्च निर्माति। इयमेव संस्कृतिः अस्माकं समाजविशेषस्य समग्र व्यवहारस्य परिसीमनं करोति। अतः इयं संस्कृतिः अस्माकं समाजस्य प्राणभूता भवति। अतः उच्यते सर्वत्र यथा आत्मानं विना वपुः न संभवति, तथैव अस्माकं समाजः संस्कृतिं विना न संभवति। यथा वपुः आत्मानं विना न संभवति, तथैव समाजः अपि संस्कृतिं विना न संभवति। इत्थं रीत्या प्रत्येकदेशस्य सर्वस्वभूता, दर्पणभूता तस्य संस्कृतिः भवति। अस्माकं भारतस्यापि काचित् संस्कृतिः विद्यते। सा संस्कृतिः संस्कृताधिष्ठिता वर्तते। नाम संस्कृतभाषाम् अधिकृत्य एव वर्तते, संस्कृतम् अधिकृत्य एव वर्तते। तस्य स्वरूपः, भारतीय संस्कृतेः स्वरूपः संस्कृतग्रन्थेषु एव तत्र दृश्यते। तत्र यथा अस्माकं संस्कृतौ विश्वबन्धुत्व भावना वर्तते, तत्र विश्वबन्धुत्व भावना वर्तते। तत्र उपनिषत्सु अथवा नीतिवचनेषु तत्र विद्यते। तत्र उच्यते यत्र विश्वं भवति एकनीडं, भूमिः माता पुत्रोऽहं पृथिव्याः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इत्यत्र सर्वत्र अत्र भवन्तः द्रष्टुं शक्नुवन्ति। इत्येतेषु सूक्तिषु तत्र विश्वबन्धुत्व भावना एव तत्र अत्र प्रस्तुता वर्तते। तथैव अस्माकं संस्कृतौ परोपकार भावना अपि वर्तते। तत्र भगवता अथवा महर्षिणा व्यासेन तत्र 18 पुराणानि रचितानि। तत्र तद्विषयकम् एकं श्लोकम् अत्र विद्यते। 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनम् इति श्लोकं वर्तते, इति श्लोकः वर्तते। पुनः कर्मवाद विषयेपि अस्माकं वर्तते। अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभम् इत्यादि अहिंसा विषये वर्तते। अहिंसा परमो धर्म।
मातृपितृगुरु अतिथि सेवा विषये भी उच्यते। पितृदेवो भव, मातृदेवो भव, अतिथिदेवो भव इत्यादि बहवः सूक्तयः, बहवः श्लोकाः संस्कृतनिबद्धाः तत्र अस्माकं ग्रन्थेषु वर्तन्ते। तत्र अस्माकम् एतादृशी संस्कृति संस्कृतग्रन्थेषु एव दृश्यते, संस्कृतग्रन्थमाध्यमेन दृश्यते। अतः अस्माभिः अवलम्बनीयं संस्कृतम्। अतः अस्माकं संस्कृतिः संस्कृताधिष्ठिता वर्तते इत्यत्र कश्चित् सन्देहः नास्ति, काचित् संशयः अपि नास्ति। अत्र सर्वेपि अस्माकं ग्रन्थाः संस्कृतभाषायाम् उपनिबद्धाः सन्ति। सर्वे जानन्ति एव, यदि वेदान् ज्ञातुं वयम् इच्छामः तदा संस्कृतं पठनीयम्। यदि श्रीमद्भगवद्गीतां यदि पठितुम् इच्छामः चेत् तदा संस्कृतं पठनीयम्। अस्माकं गौरवभूतम् इतिहासं यदि गौरवभूतः इतिहासः पठनीयश्चेत् तदा संस्कृतं पठनीयम्। यथा गौरवभूत इतिहासाः सन्ति, यथा अस्माकं महाभारतः, रामायणम्, एतत् सर्वं यदा अस्माभिः पठनीयं तदा प्रप्रथमं संस्कृतम् एव पठनीयं। संस्कृतं पठ्यते चेत् अस्माकं ये केऽपि ग्रन्थाः सन्ति संस्कृतभाषायाम् उपनिबद्धाः सन्ति, तेषां पठने, अवबोधने, अवगमने सारल्यं भवति। यथा अस्माकं 4 वेदाः, उपवेदाः, आरण्यकानि, उपनिषद्, 18 पुराणानि, एतत् सर्वं श्रीमद्भगवद्गीता सर्वं संस्कृतमयं वर्तते। पुनश्च अस्माकं ऋषीणां संहिताः, स्मृतयः, कोशग्रन्थाः, आगमाः, अस्माकं संस्कृतसाहित्यं सर्वं संस्कृतभाषायां वर्तते। न केवलम् एतत्, अपि तु कौटिल्यस्य अर्थशास्त्रं, चाणक्यस्य नीतिशास्त्रः इत्यादयः सर्वसमाजोपयोगिनः विषयाः सर्वे संस्कृतभाषायाम् एव वर्तन्ते। अस्माकम् एतेषु ग्रन्थेषु किं वर्तते, किं विद्यते? अस्माकम् एतेषु ग्रन्थेषु विद्यते खगोलविज्ञानं। तत्र दर्शनविषयकं चिन्तनं तु वर्तते एव, भाषाविषयकं चिन्तनं तु वर्तते एव, आत्मविषयकं चिन्तनं वर्तते, परञ्च एतद् अतिरिच्य अपि खगोलविज्ञानं, गणितविज्ञानं, भौतिकविज्ञानं, रसायनविज्ञानं, आयुर्वेदः, चिकित्साज्ञानं, कलाज्ञानं, वास्तुज्ञानं, बहुविधं ज्ञानं, यथा विमानज्ञानम् अपि, जलयाननिर्माणज्ञानम् अपि, बहवः वैज्ञानिकविषयाः अपि अस्माकं तत्र संस्कृतभाषायाम् उपनिबद्धेषु ग्रन्थेषु वर्णिताः सन्ति। इदानीम् एतत् भवन्तः जानन्ति एव अथवा ज्ञातव्यम् अपि, प्राचीनभारते नैके विद्वांसः अभूवन्, आचार्याः अभूवन्, यैः वेदादिशास्त्रमाध्यमेन अस्माकम् एतत् यद् इदानीं मया यद् उक्तं तेषां ग्रन्थमाध्यमेन आधुनिकविज्ञानस्य बीजारोपणं कृतं तैः आचार्यैः। यथा भास्कराचार्यः आसन्, तेन अन्तरिक्षविज्ञानविषये स्वकीयम् अनुसन्धानं विहितं। तथैव बोधायन इति आचार्याः आसन्, तैः रेखागणितं, ज्यामितिशास्त्रस्य प्रवर्तनं कृतं। तथैव अन्यः गणितज्ञः आसीत्, सर्वे जानन्ति एव, आर्यभट्टः इति प्रसिद्धः वर्तते। तेनापि बहुविधम् अनुसन्धानं कृतं। तत्सर्वं वेदम् अधिकृत्य एव आसीत्, अस्माकं इतिहासम् अधिकृत्य आसीत्, अस्माकं तत्र पुराणम् उपनिषद् अधिकृत्य आसीत्, अस्माकम् उपवेदम् अधिकृत्य आसीत्। पुनश्च बहवः एतादृशाः ऋषयः, महर्षयः
प्राचीनवैज्ञानिकाः आसन्, यथा वराहमिहिर वराहमिहिरपि एकः खगोलविज्ञानी आसीत्, सः अपि तत्र बहु प्रसिद्धः आसीत्। एतत् सर्वं तत्र संस्कृतमाध्यमेनैव, संस्कृतस्यैव एतत् सर्वं गौरवभूतं वर्तते। तत्र न केवलं तत्र ज्ञानविज्ञानविषये अपि, चिकित्साविषयेपि तत्र अस्माकं बहवः आचार्याः अभूवन्, यथा आचार्य सुश्रुतः, तत्र ते शल्यचिकित्सकाः आसन्। इत्थं रीत्या अस्माकं एतादृशः गौरवमयः इतिहासः वर्तते। एतत् सर्वं तत्र वैदेशिक आक्रमणद्वारा एतत् सर्वम् एतेषां लोपः सञ्जातः। एकम् उदाहरणं प्रस्तौमि। पूर्वं सामवेदस्य सहस्रः शाखाः आसन्। इदानीं सामवेदस्य मात्रं 3 शाखाः एव विद्यन्ते। तथैव एतादृशाः बहवः ग्रन्थाः, बहूनि शास्त्राणि तत्र लुप्तानि जातानि। अस्य कारणम् एवं वर्तते, तत् सर्वं श्रुतिपरम्परा एव आसीत्। तत्र अस्माकं सर्वं शिक्षा परंपरा गुरुकुलाधीना वर्तते। गुरुकुलेषु श्रुतिपरम्परया अध्ययनम् अध्यापनं भवति। तत्र पूर्वं सङ्गणकं नासीत्। इदानीं तु तत्र एकस्य ग्रन्थस्य सहस्रः प्रतयः सम्भवन्ति। पूर्वम् एतादृशी व्यवस्था नासीत्। ताडपत्रेषु तत्र एकस्मिन् गुरुकुले, एकस्मिन् विद्यालये एकः ग्रन्थः लिखितः भवति स्म। एकः प्रतिः एव तत्र भवति स्म। अतः तत्र अस्माकं बहूनि कारणानि सन्ति। अत्र समयाभावः वर्तते, तत्र तेषां सर्वेषां व्याख्यानम् अत्र न सम्भवति। बान्धवाः, यदि विश्वस्मिन् विज्ञानस्य विकासविषये यदि चर्च्यते, तत्र संस्कृतस्य विशिष्टं स्थानं वर्तते। परं भारते संस्कृतस्य अध्ययन अध्यापनाभावात्, अस्य उपयोगिताभावात् च इदानीं समाप्तपथे वर्तते। इदं संस्कृतं समाजे, दूरदर्शने च संस्कृतस्य विकासाय, संरक्षणाय, संवर्धनाय च सर्वे चर्चा क्रियते। तत्र तुच्छ संकीर्ण स्वार्थी जनाः राजनीति प्रेरणया उच्यते। तत्र एतत् संस्कृतं सांप्रदायिक भाषा वर्तते। तत्र उच्यते संस्कृतं केवलं पंडितजनानां भाषा वर्तते। तत्र उच्यते संस्कृतं केवलं सवर्ण भाषा वर्तते इत्यादि व्यवहारः भवति। किमर्थं यतो हि स्वतंत्र भारते संस्कृत भाषायाः प्रचाराय प्रसाराय च उचित प्रयासः न भूवन्। तत्र संस्कृतस्य विषये यदि किमपि कार्यं जायमानं वर्तते, तत् केवलं वर्तते आधुनिक विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु अथवा शिक्षण संस्थानेषु तत्र भाषारूपेण संस्कृतम् अध्याप्यते। संस्कृत शिक्षण संस्थानेषु अपि अथवा तत्र महाविद्यालयेषु अपि तत्र संस्कृतं प्रति औपचारिकं दायित्वं भवति। तत्र यत्र व्यवहारः भवति, नाम कति समयः वर्तते इदानीं यथा भवन्तः इच्छन्ति, एवं यावन्तं समयं भवन्तः इच्छन्ति तावान् वर्तते। एवं तत्र किं नाम संस्कृत विश्वविद्यालयेषु, संस्कृत महाविद्यालयेषु, संस्कृत संस्थानेषु बहुत्र तत्र बहवः अपवादभूताः अपि सन्ति।
सर्वेषां विषये अहं चर्चां न करोमि, परन्तु बहुत्र एतद् दृश्यते यत् तत्र तेषां व्यवहारे संस्कृताभावः दृश्यते। तत्र समग्रं यत् कार्यं भवति तत्र आङ्ग्लेनैव आङ्ग्लभाषायाम् एव तत्र सम्पादनं तस्य तेषां भवति। तत्र यथा यदि आङ्ग्लज्ञाः जर्मनज्ञाः यदि स्वीयभाषया एव व्यवहरन्ति तत्र अस्माकं नैयून्यं किमर्थं भवति? आङ्ग्लज्ञः यदि आङ्ग्लेन भाषमाणः गौरवम् अनुभवति तर्हि किमर्थं वयं संस्कृतेन व्यवहारे वयं खिन्नताम् अनुभवामः इति तत्र विषयः भवति। तत्र बहुत्र श्रूयते संस्कृत सन्दर्भे तत्र भाषणेषु कार्यक्रमेषु संस्कृतगोष्ठीषु तत्र संकल्पाः भवन्ति, प्रतिज्ञाः भवन्ति, संस्कृतेनैव व्यवहारः करणीयः, संस्कृतभाषायां वार्तालापः करणीयः, संस्कृतभाषायां पठनं पाठनं च विधेयम् इति बहुत्र श्रूयते। परञ्च वस्तुतः आधिक्येन एतत् संस्कृत संकल्पाः प्रतिज्ञाः नावश्यकः वर्तते, तत्र आवश्यकं तर्हि तदस्ति प्रतिव्यक्तिद्वारा कृतानां संस्कृत संबद्ध संकल्पानां प्रतिज्ञानं च क्रियान्वयनं तत् एतत् आवश्यकं। समाजे विशिष्टः जनः विशिष्टस्य संकल्पस्य क्रियान्वयनं कुर्यात्, सामान्यजनः सामान्यसंकल्पस्य क्रियान्वयनं कुर्यात्। हेलो, हरि ओम्। श्रूयते महोदय? श्रूयते। हाँ, श्रूयते एवं। तत्र अत्र बहुत्र किं नाम महाविद्यालयेषु, संस्कृतसंस्थानेषु, संस्कृत अकादमीषु अथवा अन्येषामपि विद्यालयादीनां संस्कृतविभागेषु सर्वत्र तत्र अध्ययनम् अध्यापनं पत्रव्यवहारिकं सर्वं संस्कृतेनैव तत्र परमावश्यकम्। अत्र एकः अपरः अपि विषयः मया वक्तव्यः भवति। अत्र महती भूमिका भवति संस्कृतशिक्षकाणाम्। अधुना संस्कृतं यया पद्धत्या पाठ्यते सा पद्धतिः एव क्लिष्टा भवति, दुरधिगम्या भवति। एतत् अयं विषयः अस्माभिः सर्वैः स्वीकरणीयः एव। एतावत् कालं यावत् संस्कृतस्य कठिनं स्वरूपम् अस्मत् पुरतः उपस्थापितं तेनैव तत्र संस्कृतस्य हानिः अपि सञ्जाता। तत्र उदाहरणम् अस्ति, धातुशब्दरूपरटनेनैव अस्माभिः तत्र महार्घः कालः गतः भवति, परञ्च तथापि संस्कृतं वाण्यां न स्फुरति। तत्र संस्कृत अध्यापकानाम् अपि तत्र संस्कृत छात्राणां प्रेरणायै तत्र तेषामपि महती भूमिका भवति। पाठ्यविषये रुचिजागरणं शिक्षकस्य प्रथमं प्रधानं कर्तव्यं भवति। पाठ्यविषये छात्रस्य रुचिः जागरिता भवेत्। पाठ्यविषये तत्र छात्राः कियत् कया शैल्या ते सम्यक् अवगच्छन्ति इति विषयेपि तत्र शिक्षकः चिन्तयेत्। तत्र शिक्षकस्य महती भूमिका भवति। अत्र अस्माकं शिक्षायाः आधारभूताः शिक्षकाः अपि भवन्ति, छात्राः अपि भवन्ति। यदि छात्राः शिक्षाग्रहीतारः अधिकः परिश्रमिणः भवन्ति, अधिकसंख्यायां भवन्ति, तत् स्वतः एव तस्याः शिक्षायाः प्रसारं भवति। तत्र अस्माकं तत्र पठने पाठने अस्माकं शिक्षा पद्धति भवति स्म, गुरुकुलशिक्षा पद्धति। यथा धीरज मैठाणी महोदयेन उक्तं यत् तत्र अत्र देहल्यां यत्र अहम् अस्मि तत्र गुरुकुलं सञ्चालितं भवति। अत्र मयापि अत्र गुरुकुलैव अध्ययनं विहितं। तत्र मम तत्र अस्माकं गुरुवर्याः आसन् अनन्तश्री बुभूषिताः वैकुण्ठवासिनः स्वामी श्री गोविन्दाचार्यवर्याः। तेषाम् एव कृपया अत्र देहल्यां गुरुकुलसञ्चालनं भवति। तथैव पुरातने वर्षेपि तत्र केवलं गुरुकुलानि एव आसन्।
गुरुकुलमाध्यमेनैव तत्र शिक्षाव्यवस्था आसीत्। तत्र गुरुकुले राज्ञः पुत्रः भगवान् कृष्णः भगवान् रामः अपि पठति स्म। गुरुकुले तत्र रङ्कस्य पुत्रः केवटः सुदामा अपि पठति स्म। तत्र गुरुकुले एव माध्यमेन तत्र भारतः जगद्गुरु एवं विश्वगुरु इति तत्र रूपेण प्रसिद्धः आसीत्। तर्हि इदानीम् आवश्यकं यत् एतद् वयं सर्वे संस्कृतज्ञाः सर्वेपि गुरुकुलविषये अस्माभिः चिन्तनीयम्। तत्र गुरुकुले तत्र बहवः तत्र बहूनि मन्दिराणि सञ्चालितानि भवन्ति। तत्र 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 कथं तत्र गुरुकुलम् अपि सञ्चालितं भवेत् एतस्मिन् विषयेपि अस्माभिः चिन्तनीयं। तत्र इति तु पृथक् विषयः वर्तते एव। तत्र प्रसङ्गवशात् गुरुकुलस्य प्रसङ्गः आगतः। तत्र भवन्तः सर्वे तत्र सौभाग्यशालिनः इति मया उक्तं, गौरवभूताः भवन्तः सन्ति एव। तत्र उत्तरप्रदेश संस्कृत संस्थानेन एतादृशः कार्यक्रमः आयोजितः वर्तते। एतादृशाः नैके प्रकल्पाः आयोजिताः सन्ति संस्थानेन। अस्य संस्थानद्वारा बहवः जनाः लाभान्विताः सन्ति। इदानीं तत्र मया तत्र संवादप्रकल्पः अपि दृष्टः, अत्र आयोजितः। तत्र बहु प्रसन्नः अहं सञ्जातः अस्मि। प्रमोदस्य विषयः वर्तते। एतादृशाः कार्यक्रमाः यथा समयम् आयोजिताः भवेयुः। अन्ये न केवलं उत्तरप्रदेश संस्कृत संस्थान माध्यमेन अपि तु अन्यैः द्वारा अपि तत्र अन्य संस्थाभिः द्वारा अपि तत्र एतादृशाः कार्यक्रमाः आयोजिताः भवेत्। तत्र अन्तर्जालिकमाध्यमेन अपि भवेत्। तत्र साक्षात् रूपेण अपि तत्र आयोजितः भवेत्। एतादृशाः कार्यक्रमाः आयोजिताः भवेयुः। तत्र ये अत्र प्रशिक्षणार्थिनः सन्ति तेषां कृते तत्र मम शुभाशंसाः सन्ति। ते संस्कृतस्य गौरवं, संस्कृतस्य महत्त्वं, संस्कृतस्य वैशिष्ट्यम् अधिगम्य अवगम्य च संस्कृतविषये एते प्रयासरताः सन्ति। तत्र संस्कृतभाषा सर्वासु भाषासु सरला सुबोधगम्या वर्तते, सुबोधा वर्तते। सरलया रीत्या संस्कृतभाषा अस्माभिः अवगन्तुं शक्यते। अतः स्वयं पठन्तु, अन्यान् प्रेरयन्तु। तत्र महत् प्रमोदस्य विषयः अत्र बहवः अत्र ये प्रशिक्षणार्थिनः सन्ति ते संस्कृतेतरजनाः सन्ति इति तत्र संस्कृतस्य कृते तत्र एतत् महत् उपकाराय अस्ति। तत्र ते गृहजनान् अपि प्रेरयन्तु, मित्रजनान् अपि प्रेरयन्तु कि इत्थं रीत्या उत्तरप्रदेश संस्कृत संस्थानेन तत्र संस्कृतप्रकल्पः आयोज्यते, संस्कृतभाषा शिक्षणप्रकल्पः आयोज्यते। अस्माभिः संस्कृतं पठनीयम्। इदानीं मया पूर्वम् उक्तं, यदि रामायणं ज्ञातव्यं चेत् संस्कृतं पठनीयं, वेदं ज्ञातव्यं चेत् तत्र वेदः ज्ञातव्यः चेत् संस्कृतं पठनीयम्। अस्माकम् इतिहासः ज्ञातव्यश्चेत् संस्कृतं पठनीयं। मनुष्यस्य जन्मसमयात् आरभ्य मृत्युसमयपर्यन्तं सर्वेपि यावन्तः विधयः सन्ति सर्वेपि संस्कृतभाषायां सन्ति। यदि भवन्तः संस्कृतं जानन्ति, पठन्ति, तदा भवन्तः सर्वेषां महत्त्वं वैशिष्ट्यं च अपि अवगन्तुं शक्नुवन्ति। तत्र मया तत्र समयः अधिकः स्वीकृतः, तदर्थम् अहं क्षम्यः अस्मि। तत्र संस्कृतसंस्थानाय, तत्र कार्यक्रम आयोजकाय, कार्यक्रमसञ्चालकाय, तत्र समेषां तत्र अहं नाम इति न जानामि, परञ्च तत्र धीरज मैठाणी वर्यः अस्ति, तत्र मम मित्रं वर्तते।
अन्येपि सन्ति तत्र डाक्टर् श्वेता बर्णवाल् अनया महोदया तत्र अहं तत्र सम्पर्कितः तत्र महोदयाय अपि तत्र धन्यवादाः सर्वेभ्यः मम धन्यवादाः सन्ति अहं सर्वेषां प्रति स्वकीयं कार्तज्ञं समर्पयामि धन्यवादः इति ए, उक्त्वा स्वकीयं वाणीं विरमामि धन्यवादः जयतु संस्कृतं जयतु भारतम् धन्यवादः अस्तु महोदय संस्कृतं जीवनं जीवितुं संस्कृतं व्यवहर्तुं संस्कृतं भाषयितुं संस्कृतं पाठयितुं प्रसारयितुं च अस्माकं कृते यदपेक्षितं तद्विषये अनेकैः उदाहरणैः महोदय उद्बोधनं दत्तवन्तः स्व उद्बोधनेन अस्मान् अनुगृहीतवती मार्गं च प्रशस्तीकृतवती वक्तृमहोदयाय स्वामिने सादरं धन्यवादाः भवता प्रदत्तं पाथेयं स्वीकृत्य वयम् अग्रे चलिष्यामः धन्यवादाः अग्रिमे क्रमे समागतेभ्यः धन्यवादान् व्यवहर्तुं तावत् अहं सहयोगिनीं डॉक्टर श्वेता वरणवाल भगिनीं निवेदयामि भगिनी हरि ओम् वागर्थप्रीक्तमविवेक्तमथो विवेक्तं भेदं ह्यभेदकलितं ललितं वहन्तम् वन्दे प्रपन्नजनकल्पतरूपमानम् राधामुकुन्दमुदितेन्दुमुखं सुखाब्धिम् ॐ परमात्मने नमः नमो नमः सर्वेभ्यः धन्यवादः महोदयायै अवसरः प्रदानाय उक्तिः स्मर्यते गृहानुपेतुं प्रणयादभिप्सवः भवन्ति न पुण्यकृतां मनीषिणः कृतपुण्या एव वयं यतोहि आभासिकपटले कृतनिवेदनेनैव स्वीकृतनिवेदनानां स्वामी जनार्दन आचार्याणां वयं सानिध्यं मार्गदर्शनम् उद्बोधनं च प्राप्तवन्तः महोदयेभ्यः मम पक्षतः उत्तरप्रदेश संस्कृत संस्थान पक्षतः च हार्दाः धन्यवादाः महोदयेभ्यः एवमेव मार्गदर्शनं महोदयानाम् एवमेव मार्गदर्शनम् अग्रिमकाले अपि प्राप्स्यामः इति अहं कामये धन्यवादस्य एतस्मिन्नेव क्रमे उत्तरप्रदेश संस्कृत संस्थानस्य निदेशक श्री विनय श्रीवास्तव महोदयेभ्यः प्रशासनाधिकारी श्री जितेंद्र महोदयेभ्यः डॉक्टर जगदानंद झा महोदयेभ्यः योजना पर्यवेक्षक श्री भगवान सिंह चौहान महोदयेभ्यः प्रशिक्षण प्रमुख श्री सुधीष्ट मिश्र महोदयेभ्यः प्रशिक्षण समन्वयक श्री धीरज मैठाणी महोदयेभ्यः श्री दिव्यरंजन महोदयेभ्यः सुश्री राधा महोदयाभ्यश्च हार्दाः धन्यवादाः अस्यां योजनायां संलग्नानां सर्वेषां प्रशिक्षकाणां कृते अपि धन्यवादाः प्राणभूत प्रशिक्षुभ्यः सर्वेभ्यः संस्कृत अनुरागेभ्यः धन्यवादं विज्ञापयामि अस्य सत्रस्य सञ्चालनं कृतवतीभ्यः श्रीमती सविता महोदयाभ्यश्च धन्यवादं ज्ञापयामि सर्वेभ्यः हार्दाः धन्यवादाः नमो नमः अस्तु भगिनी भवत्यै अपि धन्यवादाः भवती सर्वेषां कृते धन्यवादान् व्याहृतवती अतः भवत्याः कृते अपि धन्यवादाः बहुशः धन्यवादाः अधुना सत्रमिदं भवतां समागतानां समुपस्थित्या पदाधिकारिणां संयोजनेन ज्येष्ठानां प्रशिक्षण प्रमुख समन्वयकानां च मार्गदर्शनेन शिक्षक बान्धवानां सहभागितया सम्पन्नम्
तावत् शान्तिमन्त्राय शान्तिमन्त्राय हम अनीता भगिनीं आवाहयामि। कृपया आगच्छतु भगिनी। नमो नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। सर्वेषां नमो नमः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी सत्यशील सौन्दर्य समीरा ज्ञान जलागति सारा छल छल कल कल प्रवत दिशि दिशि पावनु संस्कृति धारा छल छल कल कल प्रवत दिशि दिशि पावनु संस्कृति धारा। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमो नमः सर्वेषां।